नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। ओम शन्नो मित्रश्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। यस्माज्जातं जगत्सर्वं यस्मिन्नेव प्रलीयते येनेदं धार्यते चैव तस्मै ज्ञानात्मने नमः। श्रीगुरुभ्यो नमः। तत्र पूर्वतनकक्षायां तावत् आत्मनः परमात्मनः अपेक्षया अभेदः प्रतिपाद्यमानः आसीत्। तत्र नैके पक्षाः उक्ताः संक्रमणं कस्य भवति इति चेत् परमात्मनः एव भवति। यतः यद्यपि जीवः परमात्मभावं प्राप्नोति तथापि जीवः यस्याम् अवस्थायां भवति तस्यामपि अवस्थायां सः परमात्मनः अभिन्न एव वर्तते इति कृत्वा परमात्मभिन्नस्य अथवा ब्रह्मभिन्नस्य कस्यचन अभावात् परमात्मनः एव उपसंक्रमणम् इति सिद्धान्तिना प्रतिज्ञातम्। इदानीं तावत् स्वपक्षे आनुकूल्यमुक्त्वा परपक्षस्य विरोधः वक्तव्यः भवति। तदर्थम् इदानीम् आरम्भः। येषां पुनरीश्वरः अन्यः आत्मनः कार्यञ्च अन्यत् तेषां भयनिवृत्तिः भयस्य अन्यनिमित्तत्वात् भय अनिवृत्तिः भयस्य अन्यनिमित्तत्वात् सतश्च अन्यस्य आत्महान अनुपपत्तिः। अर्थात् केचन तत्र परमात्मनः नाम ईश्वरादपेक्षया जीवस्य भेदं स्वीकुर्वन्ति। तथा च परमार्थत एव जीवात् ईश्वरः भिन्नः इति येषां मतम् इत्यर्थः। येषां मते परमार्थतः एव जीवादन्यः परः अनन्तरम् आत्मनः जगच्च अन्यत् सर्वं भिन्नं। तथा च भेदवादिनः ते सर्वमपि सर्वस्मात् भिन्नं नाम आत्मनः अपेक्षया जीवो भिन्नः एवमेव आत्मनः अपेक्षया जगदपि भिन्नं। यतः तत्र सांख्यमते स्वीक्रियते। सांख्यमते तावत् जगद्भिन्नमस्ति स्वकारणापेक्षया स्वकारणं प्रकृतिः। अतः पुरुषापेक्षया जगद्भिन्नमस्ति तत्र। एवमेव न्यायमते तावत् ईश्वर जीवात्मन नाम जीवेश्वरयोः भेदः तत्र स्वीक्रियते। जीवः भिन्नः ईश्वरः भिन्नः इति। तर्हि येषां मते जीवात् जगच्च भिन्नः कश्चन ईश्वरः अस्ति इति यत्र स्वीक्रियते तेषां मते इयम् आपत्तिः प्रदर्श्यते। का आपत्तिः? येषां पुनः ईश्वरः अन्यः आत्मनः आत्मापेक्षया ईश्वरो अन्यः इति स्वीक्रियते। कार्यञ्च अन्यत् कार्यं नाम जगत् जगच्च तस्मादन्यत् इति यैः स्वीक्रियते तेषां मते भय अनिवृत्तिरिति इति आपत्ति। भय अनिवृत्तिः। पूर्वं तु अभयं प्रतिष्ठां विन्दते इत्यस्मात् तेषां ये च तत्र आत्मसाक्षात्कारं प्राप्तवन्तः तादृशानां कृते भयं न भवति। अभयं प्रतिष्ठां विन्दते इत्युक्तमासीत् तदिदानीं न सिद्ध्यति। कुतः? जीवापेक्षया
अन्यः ईश्वरः वर्तते इति तेषां मतम्। यावत्पर्यन्तं स्वापेक्षया नाम स्वात्मनः अपेक्षया कश्चन भिन्नः अस्ति इति सिद्ध्यति नाम भवति, तावत्पर्यन्तं भयहेतुः कश्चन अस्ति इत्येव अर्थः। अतः भय अनिवृत्तिः इति तेषां मते आपद्यते, तदानीं श्रुतिविरोधः। तथा च येषां भेदवादिनां मते तावत् तत्र भय अनिवृत्तिः इति आपत्तिः। कुतः? भयस्य अन्यनिमित्तत्वात्। भयं कदा उत्पद्यते? भयं सर्वदा अन्यनिमित्तं भवति, स्वात्मभिन्ननिमित्तं भवति। अतः सतश्च अन्यस्य आत्महान अनुपपत्तिः। नाम तत्र तेषां मते भयं न निवर्तते इति एका आपत्तिः। कुतः? भयं सर्वदा अन्यनिमित्तं भवति। तेषां मते ईश्वरस्यापि नित्यत्वं, किन्तु ईश्वरस्य भेदोऽपि नित्यः। जीवापेक्षया ईश्वरस्य यः भेदः सोऽपि नित्यः तेषां मते। अतः किं जातम्? अयञ्च भेदः यावत्पर्यन्तं तिष्ठति तावत्पर्यन्तं स्वात्मभिन्नः कश्चन अस्ति इति सिद्ध्यति। एतावता भयहेतुत्वं तु भयहेतुः कश्चन वर्तते इति सिद्धम्। अतः भयनिवृत्तिः न भवति इति प्रथमः आक्षेपः तेषां मते। अनन्तरं सतश्च अन्यस्य आत्महान अनुपपत्तिः। अर्थात् यदि तादृशः भेदः सन् नाम नित्यः इत्युच्यते, अर्थात् परमार्थतः तत्र अन्यस्यापि सतः ईश्वरस्य विद्यया नाशः संभवति इति यदि स्वीक्रियते, अर्थात् तत्र यद्यपि परमार्थतः जीवात् ईश्वरः भिन्नः, तथापि ईश्वरस्यैव नाशः विद्यया नाशः संभवति। यदा ज्ञानं भवति तदानीम् ईश्वरोऽपि नश्यति इति यदि स्वीक्रियते तेषां मते, तदानीं भयनिवृत्तिर्भवति खलु। ईश्वरः नित्यश्चेदेव खलु भयं न निवर्तते। ईश्वरः अनित्यः, विद्यया नश्यति, नाम आत्मसाक्षात्कारे सति ईश्वरः नश्यति इति स्वीकर्तव्यं। तदानीं भयहेतुः कश्चन द्वितीयः न वर्तते इत्यतः भयनिवृत्तिरपि जायते। ईश्वरापेक्षया जीवस्य भेदोऽपि सुस्थः इति मनसि निधाय आक्षेपं करोति पूर्वपक्षी। तथा तु न स्वीकर्तुं शक्यते इति सिद्धान्तिना उच्यते। कुतः? नासतो विद्यते भावः नाभावो विद्यते सतः इत्याद्युक्तप्रकारेण यदि नित्यः तर्हि कथं तस्य निवृत्तिः भवितुमर्हति? ईश्वरस्य तु भवता नित्यत्वं स्वीक्रियते खलु। तर्हि ईश्वरस्य नित्यत्वं स्वीकृत्य कथं भवता तत्र तस्य निवृत्तिः कथं स्वीक्रियते? अतः भयनिवृत्तिः स्यादित्येतावता ईश्वरस्यापि निवृत्तिः स्याद् इति वक्तुं न शक्यते ईश्वरस्य नित्यत्वात्। तदेव उच्यते सतश्च आत्महान अनुपपत्तिः। सत् चेत्, सन् चेत्, नित्यं चेत् न निवर्तते। न च असतः आत्मलाभः। एवमेव असतः आत्मलाभः। असतः नाम यत् कदापि नास्ति तस्य स्वरूपप्रतिपत्तिरपि नास्ति, उभयोऽपि नास्ति। अस्ति चेत् तस्य नाशो नास्ति, नास्ति चेत् तस्य अस्तित्वं कदापि न संभवति। यथा शशशृङ्गादेः असतः आत्मलाभो नास्ति। आत्मलाभो नाम कोऽर्थः? उत्पत्तिरित्यर्थः। तर्हि उत्पत्तिः यथा असतः न भवति, तथैव ईश्वरस्य परमार्थनित्यस्य नाशोऽपि नोपपद्यते। अतः इदानीं यावत्पर्यन्तं जीवभिन्नः कश्चन ईश्वरः नित्यः वर्तते इति स्वीक्रियते, तावत्पर्यन्तं भयहेतुः कश्चन द्वितीयपदार्थः उपलभ्यते इत्यतः भयनिवृत्तिः न स्यात्। सापेक्षस्य अन्यस्य भयहेतुत्वमिति चेत् पुनः आक्षिप्यते पूर्वपक्षिणा। तत्र किञ्चित् परिष्कारं करोति सः। ईश्वरः जीवात् परमार्थतो भिन्नः, तथापि सापेक्षस्य अर्थात् सः ईश्वरः सापेक्षः, कर्मसापेक्षः सः, धर्माधर्मसापेक्षः सः। यथा जीवस्य धर्मो वा अधर्मो वा वर्तते तत्सापेक्षेण सः सृष्टिं करोति। अतः सापेक्षस्य अन्यस्य भयहेतुत्वम् अर्थात् धर्माधर्मादि निमित्तापेक्षः यः ईश्वरः सः भयहेतुः इति स्वीकर्तव्यम् इत्यर्थः। स्यापि पटादेः नाशो दृष्टः इत्यादि तत्र
व्याख्याने अस्ति ननु ईश्वरस्य प्राणिकर्मसापेक्षस्यैव अस्माभिर्भयहेतुत्वम् उपेयते न सत्तामात्रेण अर्थात् यदा जीवः संसारावस्थायां वर्तते तस्याम् अवस्थायां कर्म अनुभोक्तव्यमेव वर्तते यतः तस्य ज्ञानं न जातमस्ति ज्ञानं न उत्पन्नमस्ति यावत्पर्यन्तं ज्ञानं नोत्पद्यते तावत्पर्यन्तं किं भवति तस्य अज्ञानादिकमस्ति अविद्यादिकमस्ति धर्माधर्मादिकमस्ति इति कृत्वा तावत्पर्यन्तं तत्तत् कर्मफलस्य अनुभवः तेन तेन जीवेन नाम कर्तव्य एव भवति तथा च किं जातं तेषां तु येषाम् अविद्या वर्तते तेषां कृते तत्तत् कर्मवशादेव अथवा वासनावशादेव प्राणिकर्म सापेक्षः एव ईश्वरः भयहेतुर्भवति विदुषां तु तादृशधर्माधर्मादिकं न भवति इति कृत्वा ईश्वरः अस्ति चेदपि भयहेतुर्न भवति इति स्वीकुर्मः इति पूर्वपक्षी किञ्चित् परिष्करोति समतम् अवगम्यते वा इदानीं पूर्वपक्षी किं वदन्नस्ति नाम तत्र ईश्वरः जीवात् भिन्नः इति स्वीक्रियते चेदपि भयहेतुत्वम् इति नाम अभयप्राप्तिः इति यद्वर्तते तत् विदुषां सिद्ध्यत्येव इति वक्तुं सः किञ्चित् परिष्करोति समतं कथं केवलः ईश्वरः सत्तामात्रेण भयहेतुरिति न धर्माधर्मादिनिमित्तः ईश्वरः भयहेतुः अर्थात् यावत्पर्यन्तं जीवस्य अज्ञानं वर्तते कर्म च वर्तते तावत्पर्यन्तं सः भयहेतुः वस्तुतः विदुषां तु भयहेतुः न भवति ईश्वरः यद्यपि द्वितीयाद्वै भयं भवति इत्यस्ति किन्तु कीदृशः द्वितीयः सः धर्माधर्मादिनिमित्तः द्वितीयः चेदेव भवति ईश्वरस्तु इदानीं धर्माधर्मादिनिमित्तः येषां धर्माधर्मादिकं वर्तते कर्म वर्तते तेषां कृते भयहेतुः इदानीं तु विद्वान् विदुषः ज्ञानाग्निना तस्य कर्म नष्टमस्ति इति कृत्वा तादृशस्य नष्टकर्मणः भयहेतुः न भवति ईश्वरः इति पूर्वपक्षी वदति तदानीमुच्यते सापेक्षस्य अन्यस्य भयहेतुत्वमिति चेन्न तस्यापि तुल्यत्वात् इति निराक्रियते तत्र ईश्वरं प्रति सहायभूतः कः वर्तते धर्मादि तर्हि तादृशधर्मादीनामपि भवतः मते नाम सांख्यमते किं स्वीक्रियते नित्यत्वं स्वीक्रियते यतः धर्मादयः अपि तत्र प्रकृतितः एव उत्पन्नाः वर्तन्ते प्रकृतिपरिणामभूताः एव सन्ति ते अपि च ते सर्वे नित्याः इति भवतः मते तर्हि यदि धर्माधर्मादिकं नित्यं तर्हि तत् सर्वदा भवत्येव तस्य नाशः इति न कदापि सम्भवति इति कृत्वा तस्यापि तुल्यत्वात् इति आचार्यैः तस्यापि तुल्यत्वात् इति वाक्येन किमुक्तं तस्यापि धर्माधर्मादीनामपि अथवा धर्माधर्मादिकं यद्भवति तस्यापि तुल्यत्वात् नाम नित्यत्वं इति यद्वर्तते तत् तुल्यत्वं वर्तते इत्यर्थः तर्हि नित्यं चेत् न निवर्तते चेत् भयमपि न निवर्तते इत्यर्थः यतः निमित्तमस्ति यावत्पर्यन्तं निमित्तं तावत्पर्यन्तं नैमित्तिकमपि भवत्येव संशयाः सन्ति वा अतः तस्यापि तुल्यत्वात् इति पूर्वपक्षिणः उपरि सिद्धान्तिना आक्षेपः कृतः तर्हि भवतः मते ईश्वरस्य जीवापेक्षया भेदं स्वीकृत्यापि एतत् भयनिवृत्तिः सम्पादयितुं न शक्या एवमेव सापेक्षस्य ईश्वरस्य भयहेतुत्वमिति स्वीकृत्यापि भयहेतुपादनं कर्तुं न शक्यते इति प्रतिपादितं कुतः धर्माधर्मादीनामपि सांख्यमते नित्यत्वात् यद् अधर्मादि अनुसहायीभूतं नित्यमनित्यं वा निमित्तमपेक्ष्य अन्यद्भयकारणं स्यात् तस्यापि तथाभूतस्य आत्महान अभावात् भय अनिवृत्तिः आत्महानेव सदसतोः इतरेतरापत्तौ सर्वत्र अनाश्वास एव यद अधर्मादि अनुसहायीभूतम् अर्थात धर्माधर्मादि सहायीभूतम् नित्यम अनित्यं वा निमित्तमपेक्ष्य नाम किञ्चित् निमित्तं तर्हि तत्र नित्यम् अनित्यं धर्मः नित्यः इति केषाञ्चन मते धर्मः अनित्यः इति केषाञ्चन मते तर्हि तादृश नित्यं वा अनित्यं वा भवतु यत् तत्र अधर्मादि सहायीभूतं नित्यमनित्यं वा
निमित्तमपेक्ष्य अथवा नित्यमनित्यं स्यात् तस्यापि तथा भूतस्य आत्महान अभावात् अर्थात् नित्यम् अनित्यं वा यत् अन्यद्धर्मादिलक्षणं वर्तते निमित्तमपेक्ष्य अन्यद्ब्रह्मभयकारणं स्यात् तस्यापि तथा भूतमादेः आत्मनाश अभावात् अर्थात् तस्यापि नित्यत्वं भवता स्वीकर्तव्यमेव यत्किञ्चित् सः निमित्तमपेक्ष्य भयहेतुः भवति इत्युच्यते चेदपि यः भयहेतुः तस्य नित्यत्वं भवता स्वीक्रियते एव तस्य नित्यत्वं स्वीक्रियते चेत् द्वैताभावः कदापि न सम्भवति यावत् पर्यन्तं द्वैतस्य अवस्थितिः स्वीक्रियते तावत् पर्यन्तं भयहेतुः कश्चन अस्ति इत्येव अर्थः अतः तस्यापि तथा भूतस्य आत्मनाशाभावात् भय अनिवृत्तिः द्वितीयस्य सत्त्वं यावत् पर्यन्तं भवति तावत् पर्यन्तं भयहेतुः अस्ति इत्येव अर्थः तद नाम तस्य अनाशे भयनिवृत्तेरपि अनाशः अतः आत्महान अभावात् भय अनिवृत्तिः आत्महानेव सदसतोः इतरेतर आपत्तौ सर्वत्र अनाश्वास एव यदि निवृत्तिः स्वीक्रियते नित्यस्यापि तदानीं किं नित्यानित्ययोः परस्पर मिश्रीकरणं स्यात् परस्पर तत्र परस्परात्मत्वं स्यात् तदानीं सर्वत्र अनाश्वासः स्यात् सर्वत्र अनाश्वासः नाम नित्यं किम् अनित्यं किमिति विवेक्तुमेव न शक्येत कुतः नित्यं चेदपि निवर्तते चेत् तर्हि इदानीं शशशृङ्गस्यापि सत्यत्वं स्वीकर्तव्यं स्यात् एवमेव ब्रह्मणः अपि असत्त्वं स्वीकर्तव्यं स्यात् सर्वत्र अनाश्वासप्रसङ्गः किन्तु एते दोषाः ये दोषाः इदानीं सिद्धान्तिना पूर्वपक्षिणाम् उपरि प्रदर्शिताः ते दोषाः सिद्धान्तिनां मते न वर्तन्ते इति प्रदर्शयितुं सिद्धान्ती आरभते एकत्वपक्षे पुनः इत्यनेन मम पक्षे तु एवं नास्ति सिद्धान्त स्वमते तु एवं नास्ति एकत्वपक्षे पुनः सनिमित्तस्य संसारस्य अविद्याकल्पितत्वाददोषः तर्हि भवतः सिद्धान्तिनः मते कथं व्यवस्थापनमिति चेत् किन्तु सनिमित्तस्य संसारस्य संसारः निमित्तसहितः निमित्तं किं धर्माधर्मादिकं तर्हि धर्माधर्मादि निमित्तसहितस्य संसारस्य अविद्याकल्पितत्वम् अस्माभिः स्वीक्रियते यथा भवतां मते जगतः नित्यत्वं स्वीक्रियते ईश्वरस्य नित्यत्वं स्वीक्रियते न तथा अस्माभिः आवयोः नित्यत्वं स्वीक्रियते कुतः उभयोरपि अविद्या कल्पितत्वं समानं वर्तते ईश्वरोऽपि माया परिकल्पित एव खलु अतः मायावच्छिन्न चैतन्यमित्युच्यते तर्हि मायायाः सत्त्वे एव ईश्वरस्यापि सत्त्वं स्वीकर्तव्यं तर्हि ईश्वरोऽपि न नित्यः अस्माकं मते एवमेव जगदपि न नित्यं तथा च उभयोरपि अविद्यापरिकल्पितत्वं तु समानं तैम्रिकदृष्टस्य हि द्वितीयचन्द्रस्य न आत्मलाभो नाशो वा अस्ति वस्तुतः उत्पत्तिर्वा वस्तुतः नाशो वा आरोपितस्य न भवति अर्थात् शुक्तौ रजतम् अध्यस्यते इत्युक्ते शुक्तौ वस्तुतः रजतम् उत्पद्यते इति तु नास्ति अनन्तरं तादृशभासमानस्य रजतस्य नाशः वस्तुतः भवति इति तु नास्ति कुतः वस्तुतः अस्ति चेदेव खलु तस्य वस्तुतः नाशः वक्तव्यः इदानीं तु तद् वस्तुतः नास्त्येव रजतं तर्हि अविद्यते नाशोऽपि नास्ति तर्हि कथं भासते इति चेत् अविद्यापरिकल्पितत्वादेव भासते तथा च आरोपितत्वादेव भासते इति वक्तव्यम् तदेव दृष्टान्तेन उच्यते तैमिरिकदृष्टस्य हि द्वितीयचन्द्रस्य तैमिरिकदृष्टस्य नाम तिमिरदोषः इति कश्चन चक्षुषि विद्यमानः दोषः तादृश दोषवता पुरुषेण दृष्टस्य द्वितीयचन्द्रस्य न आत्मलाभो वा नाशो वा अस्ति इत्युक्ते अज्ञानवशकः सन् यः द्वितीयं किञ्चित् अन्यत् अविद्यमानं किञ्चित् आरोपयति एतावता तस्य वस्तुतः स्थितिर्वा नाशो वा उत्पत्तिर्वा भवति इति न कुतः अविद्या एव कारणम् अविद्या परिकल्पितत्वं खलु उच्यते भवतां मते तु वस्तुतः तेषां सत्त्वम् उच्यते अस्माकं मते तु अनिर्वचनीयत्वम् उच्यते तर्हि अनिर्वचनीयत्वं नाम किम् आरोपितत्वमेव तत् अविद्या परिकल्पितत्वमेव तत् वस्तुतः अस्ति वा नास्ति वस्तुतः नास्ति वा नास्ति चेदपि भासते तर्हि एतादृशभासमानत्वमेव यस्य शरीरम् अनिर्वचनीयत्वमेव यस्य शरीरं तस्य तु एवं रूपेण विद्यमानोऽपि अविद्यमानसमः
अथवा विद्यमानोऽपि विद्यमानत्वेन व्यवह्रियते इति तु समानम्। विद्याविद्ययोः तद्धर्मत्वमिति चेन्न प्रत्यक्षत्वात्। विद्ययोः तद्धर्मत्वमिति अर्थात् विद्या वा अविद्या वा ज्ञानं वा अज्ञानं वा तद्धर्मत्वम् आत्मधर्म तयोः आत्मधर्मत्वं स्वीकर्तव्यम्। तदानीं किं भवति आत्मधर्मत्वे तावत् धर्मधर्मिणोः अभेदः इति कृत्वा एकत्वं भवति। तथा च निमित्तमस्ति चेदपि निमित्तं किं धर्मो वा अधर्मो वा तर्हि तादृशधर्माधर्मयोः आत्मधर्मत्वं स्वीक्रियते चेत् धर्मिणः अपेक्षया धर्माणाम् अभेदः जातः। एतावता किं सिद्धम् एकत्वं सिद्धम्। तथा च निमित्तमपि स्वीकृतं भवति एकत्वमपि स्वीकृतं भवति खलु इति आक्षेपः। तन्न सम्भवति इति निराक्रियते। कुतः विद्याविद्ययोः आत्मधर्मत्वम् इत्युक्ते तत् पारमार्थिकरूपेण आत्मधर्मत्वं वा अथवा कल्पितत्वेन रूपेण वा। पारमार्थिकत्वेन रूपेण तत्र एतत्तु न सम्भवति। किं विद्याविद्ययोः आत्मधर्मत्वं न सम्भवति। अनन्तरं तत्र नाम काल्पनिकञ्चेत् न भवति। विद्याविद्ययोः आत्मधर्मत्वं काल्पनिकं न भवति। वास्तविकञ्चेत् तदपि न सम्भवति इति इदानीं विकल्पस्य समाधानमुच्यते। इति चेन्न प्रत्यक्षत्वात्। प्रत्यक्षत्वात् इत्यनेन किं निराक्रियते विद्याविद्ययोः आत्मधर्मत्वं पारमार्थिकम् इति पक्षं निराकुर्वन्ति। कथं प्रत्यक्षत्वात् इति। प्रत्यक्षत्वात् नाम कोऽर्थः विवेकाविवेकौ रूपादिवत् प्रत्यक्षौ उपलभ्येते। अर्थात् विवेकः अविवेकः विद्या अविद्या विवेकः ब्रह्म नाम शरीरादिभ्यः भिन्नतया यद् आत्मज्ञानं तत्र प्रत्यगात्मनः ज्ञानम् इत्यर्थः विवेकः। अविवेकश्च अविवेकः नाम तद्विरुद्धज्ञानम् इत्येवं विवेकः अविवेकश्च रूपादिवत् प्रत्यक्ष उपलभ्येते। यथा रूपादीनि उपलभ्यन्ते प्रत्यक्षादिप्रमाणैः तद्वदत्रापि विवेकाविवेकौ प्रत्यक्षेणैव उपलभ्येते अंतःकरणस्थौ। तथा च तौ धर्मौ अंतःकरणे विद्यमानौ न तु आत्मनि विद्यमानौ। अयञ्च धर्मात्मा अयञ्च अधर्मात्मा इति यदा उच्यते तदानीमपि तस्य अंतःकरणे विद्यमानत्वेन तज्ज्ञातव्यं न तु आत्मनि विद्यमानत्वेन। कुतः धर्माधर्मादिभ्याम् अथवा धर्माधर्मादिभ्यः व्यतिरिक्तः आत्मा इति श्रुतौ बहुत्र इदं श्रुतमस्ति। तथा च धर्माधर्मादि धर्मैः आत्मा न संयुज्यते। अतः तर्हि अयं धर्मः अथवा तत्र विवेकाविवेकौ कुत्र भवतः इति चेत् तत्र अंतःकरणे भवतः न तु वस्तुतः आत्मनि। तर्हि अंतःकरणधर्माः एते न हि रूपस्य प्रत्यक्ष। यतः तत् प्रत्यक्षं भवति। प्रत्यक्षं नाम कोऽर्थः दृश्यत्वं तत्र वर्तते इत्यर्थः। यद्दृश्यम् एवं खलु तत् सर्वम् अंतःकरणधर्म एव भवितुमर्हति। यथा कामादयः तद्वत् विवेकः अविवेकश्च। न हि रूपस्य प्रत्यक्षस्य सतः दृष्टधर्मत्वम् अर्थात् आत्मनः धर्मः भवतु विवेकः अथवा अविवेकः इति भवतः अभिप्रायः। आत्मधर्मो नाम कः दृष्टधर्मः इत्यर्थः। किन्तु एतौ विवेकाविवेकौ तत्र दृश्यपदार्थौ वर्तेते। दृश्यपदार्थौ नाम तत् दृष्ट्रा विषयीक्रियेते इत्यर्थः। ये विषयाः दृष्ट्रा विषयीक्रियन्ते ते विषयाः आत्मधर्माः के कथं भवितुमर्हन्ति न कथञ्चित् भवितुमर्हन्ति। अतः आत्मधर्माः भवन्तु इति भवतः आक्षेपः। विवेकाविवेकौ आत्मधर्मौ न अपि तु अंतःकरणधर्मौ। कुतः यतः आत्मनः दृष्टत्वात् तथा च एतेषां दृश्यत्वात्। दृश्यं द्रष्ट्रा भिन्नम् इति व्याप्तिरस्ति। अतएव द्रष्टा आत्मा। तस्मात् इदं दृश्यं नाम एतौ दृश्यौ विवेकाविवेकौ दृश्यौ भिन्नौ इति ज्ञायते। न हि रूपस्य प्रत्यक्षस्य सतः दृष्टधर्मत्वम् अर्थात् रूपं दृश्यं वर्तते अत एव आत्मधर्मो न भवति इत्यर्थः। तद्वद् अत्रापि अविद्या च स्वानुभवेन रूप्यते मूढोऽहम् अविविक्तं मम विज्ञानमिति। अविद्या च स्वानुभवेन किञ्च अविद्या अविवेकः नाम इदानीं किमुक्तं भवति विवेको वा अविवेको वा दृश्यौ इत्युक्तम्। दृश्यौ इति यदि उच्यते तदानीं तस्य किं वक्तव्यम् आकारः वक्तव्यः भवति। कः आकारः अर्थात् तेषां प्रत्यक्ष ज्ञानस्य आकारः कः
तथा अविद्या अनुभूयते विद्या अनुभूयते इत्यस्ति वा इति प्रश्नः तदानीमुच्यते सत्यमस्ति। कथमस्ति? अविद्या च स्वानुभवेन रूप्यते मूढोऽहम् अविविक्तं मम विज्ञानम् इति। यदा गुरुः शिष्यं पृच्छति किम् आत्मनः स्वरूपं जानासि इति, तदानीं शिष्यः किं वदति? अहम् आत्मनः तत्र विवेको नास्ति मम, आत्मानं न जानामि इति वदति सः। आत्मनः स्वरूपं न जानामि इति वदति। तथा च अविद्या च स्वानुभवेन रूप्यते। तदा इदानीं किं जातम्? अविद्यायाः अविद्याविषयक अनुभवः अस्माकं सर्वेषां वर्तते, नाहं जानामि इति। तर्हि अविद्या तत्र प्रत्यक्षीक्रियते इत्यर्थः। तर्हि प्रत्यक्षेण अविद्यायाः अनुभवो वर्तते इत्यत्र इदं प्रमाणम्। अविद्या च स्वानुभवेन रूप्यते मूढोऽहम् अविविक्तं मम विज्ञानमिति। अहं मूढः, अहं न जानामि इत्यादि ज्ञानेषु विषयीक्रियमाणं किं तत्? आत्मविषयक अज्ञानमेव तत्। तथा च अविद्याविषयक प्रत्यक्षज्ञानमस्माकमस्ति, अत एव अविद्या दृश्यपदार्थः। तथा विद्याविवेको अनुभूयते। एवमेव विद्यापि तथैव, विवेकोऽपि तथैव। उपदिशन्ति च अन्येभ्यः आत्मनः विद्यां बुधः। अर्थात् यदा गुरुः शिष्यं बोधयति, आत्मविषयकविवेकम् उत्पादयति, तदानीं गुरुः तद्विवेकं मनसि निधाय अथवा तद्विवेकम् अनुभूय खलु सः बोधयति। अनुभूय इत्यस्य कोऽर्थः? गुरोः अनुभवविषयत्वं वर्तते विवेके इत्यर्थः। तथा च विवेकोऽपि अनुभवविषयः वेद्यः। वेद्यो नाम किं? दृश्यम् इत्यर्थः। तर्हि यद्वेद्यं तद्दृश्यं। विवेकोऽपि वेद्यः, अविवेकोऽपि वेद्यः, अत एव दृश्यपदार्थौ ते। यदि दृश्यपदार्थौ, तर्हि दृक् धर्माः न भवितुमर्हन्ति, दृक् धर्मौ न भवितुमर्हतः। तथा च अन्ये अवधारयन्ति। अवधारयन्ति नाम तत् केचन बोधयन्ति, केचन स्वयं अनुभवे आनयन्ति विवेकं। तर्हि विवेकोऽपि वेद्यः, अविवेकोऽपि वेद्यः, विद्याविद्ययोः एवं रूपेण दृश्यत्वं समानम्। तस्मात् नामरूपपक्षस्यैव विद्याविद्ये नामरूपे च न आत्मधर्मौ। तथा च एवं रूपेण विद्याविद्ये यौ उच्येते अथवा विद्याविद्ये ये उच्येते ते नामरूपपक्षस्यैव, अर्थात् नामरूपान्तर्गततया ते वर्तन्ते वस्तुतः, न तु तत् आत्मधर्माः इत्यर्थः। आत्मधर्मत्वेन न वर्तन्ते इत्यर्थः। तस्मात् नामरूपपक्षस्यैव विद्याविद्ये नामरूपे च न आत्मधर्मौ। नामरूपे च न आत्मधर्मौ। नाम च रूपं च एतद् भिन्नमेव वर्तते। नामरूपयोः निर्वहिता ते यदन्तरा तद्ब्रह्म इति प्रमाणमपि प्रदर्शयन्ति। नामरूपयोः निर्वहिता नाम नाम च रूपं च यदपेक्षया उत्पद्यन्ते। अतः अपि च यदन्तरा नाम ततः आन्तरं तत्। आन्तरं नाम आत्मा नामरूपाभ्याम् आन्तरः इत्युक्ते तद्भिन्नः इत्यर्थः। आन्तरमिति कदा वक्तुं शक्यते? तद्भिन्नत्वेव वक्तुं शक्यते। अतः नामरूपयोः अन्तरम्, अन्तः विद्यमानम् इत्युक्ते भिन्नम् इति जातम्। किं भिन्नम्? आत्मपदार्थः भिन्नः, नामरूपाभ्यां भिन्नः इति ज्ञायते। अतः यदन्तरा तद् ब्रह्म भिन्नम्। कस्मात् भिन्नम्? नामरूपाभ्यां भिन्नम्। ततः तर्हि नामरूपपक्षे विद्यमानयोः विद्याविद्ययोः आत्मधर्मत्वं स्वीकर्तुं न शक्यते इत्यत्र इदं प्रमाणम्। अतः इदानीं विद्याविद्ययोः आत्मधर्मत्वं स्वीकृत्यापि तदेकत्वं सम्पादयितुं न शक्यते। यतः एकत्वं सम्पादयितुं न शक्यते, अत एव भयनिवृत्तिः अपि सम्पादयितुं न शक्यते। अतः भवतः मते अयं दोषः अस्त्येव। ते च पुनर्नामरूपे सवितरि अहोरात्रेव कल्पिते न परमार्थतः विद्यमाने। किञ्च एते नामरूपे अपि कल्पिते एव। कथं कल्पिते? सवितरि अहोरात्रे। सवितरि अहोरात्रे नाम सूर्यः अस्तं गच्छति इत्युच्यते। सूर्यः वस्तुतः अस्तं गच्छति वा? न कदापि अस्तं गच्छति, न कदापि उदेति। सूर्यस्य सर्वदा तत्र प्राज्वल्यमानत्वम् अथवा जाज्वल्यमानत्वम् अस्त्येव। प्रकाशः तस्य स्वरूपभूतं वर्तते, कदापि प्रकाशस्य अभावो न वर्तते। तथापि सूर्यः अस्तङ्गतः, अद्य सूर्यो नास्ति, अद्य सूर्यो नागतः, श्वः सूर्यः आगमिष्यति इत्यादि व्यवहाराः भवन्ति। एते व्यवहाराः कल्पिताः एव। तद्वदत्रापि नामरूपयोरपि कल्पितत्वमेव, न परमार्थतः विद्यमाने नामरूपे। परमार्थतः विद्यमानत्वं नास्ति नामरूपयोः। अभेदे एतमानन्दमयमात्मानोपसङ्क्रामति इति कर्मकर्तृत्व अनुपपत्तिरिति चेत् पुनः आक्षिपति सः,
अस्तु एवं रूपेण जीवेश्वर नाम जीवपरमात्मनोः अभेदं स्वीकृत्य उपसङ्क्रमणं परमात्मनः एव इति भवता प्रतिपाद्यते। अस्तु तर्हि एवं रीत्या अभेदः स्वीक्रियते चेत् एतमानन्दमयमात्मानम् उपसङ्क्रामति इति प्रकृत उपसङ्क्रमणश्रुतिः या वर्तते सा श्रुतिः विरुध्यते खलु। कुतः? भेदः अस्ति चेदेव खलु प्राप्तिः भवितुमर्हति। तर्हि प्राप्त्यर्थः भवता स्वीक्रियते उपसङ्क्रमणशब्दस्य। तर्हि यदि प्राप्यते इत्युच्यते तदानीं स्वभिन्नस्य प्राप्तिः वक्तव्या भवति। तर्हि स्वभिन्नं किञ्चित् प्राप्यते इति वक्तव्यं। स्वभिन्नं नास्ति अत्र। कुतः? भवता अभेदः स्वीक्रियते। अभेदे भेदः नास्ति। भेदाभावे सङ्क्रमणं न सम्भवति इति पूर्वपक्षेण आक्षिप्यते। तन्निराक्रियते इति चेन्न विज्ञानमात्रत्वात् सङ्क्रमणस्य। इदानीं सङ्क्रमणशब्दस्य कः अर्थः इति सिद्धान्तिना तत्र स्पष्टीक्रियते। प्रवेशः नार्थः। सङ्क्रमणं नाम अत्र प्रवेश इति न, अपि तु किं? विज्ञानमात्रत्वं। विज्ञानमात्रत्वं नाम तत्र तद् अनुभवः इत्यर्थः, तस्य दर्शनम् इत्यर्थः। अतः सङ्क्रमणस्य प्राप्तिरूपः अर्थः अत्र न स्वीक्रियते इत्यर्थः। तथा च ब्रह्मात्मैकत्वविज्ञानमत्र उच्यते सङ्क्रमणशब्देन। ब्रह्मात्मैकत्व नाम ब्रह्म आत्मनोः अभेद अनुभवः। तादृश अनुभवात्मकज्ञानेन किं भवति? भ्रमस्य निवृत्तिर्भवति। तर्हि भ्रमनिवर्तक ब्रह्मात्मनोः अभेद अनुभवः एव सङ्क्रमणशब्दार्थः। पुनरपि उच्यते सङ्क्रमणशब्दस्य कः अर्थः? तत्र संसारकारणीभूत भ्रमः यः वर्तते तन्निवर्तकः ब्रह्मात्मैकत्वविज्ञानम् अथवा तदनुभवः, ब्रह्मात्मैकत्वानुभवः एव अत्र सङ्क्रमणशब्दस्य अर्थः। अतः तदेव उच्यते विज्ञानमात्रत्वात् सङ्क्रमणस्य। न जलूकादिवत् सङ्क्रमणम् इह उपदिश्यते। अर्थात् भवतः मनसि किं वर्तते? सङ्क्रमणं नाम प्राप्तिः, प्राप्तिर्नाम अन्यः अन्यत् प्राप्नोति। तर्हि नाम यः प्राप्ता वर्तते यच्च प्राप्नोति तयोर्मध्ये भेदः अवश्यं भवेदिति भवतः आशयः। तथा अत्र प्राप्तिर्नास्ति। यथा जलूका इति कीटः भवति, सा जलूका किं करोति? पूर्वतनतृणेपि शरीरस्य अर्धभागं स्थापयित्वा अपरस्मिन् तृणे स्वशरीरस्य अग्रभागं संस्थाप्य तत् सम्यक् गृहीत्वा अग्रिम सस्यभागं सम्यक् गृहीत्वा पूर्वतनभागं त्यजति। तर्हि एवं रूपेण जलूका सस्यात् सस्यान्तरं गच्छति। एवं रूपेण अत्र प्रवेशः नाम अन्नमयात् प्राणमयं, प्राणमयात् मनोमयम् इति आत्मा गच्छति इति नार्थः। तादृशप्राप्तिः अत्र नोच्यते। तथा प्राप्तिः अस्ति यदि स्वीक्रियते तदानीम् अवश्यं भेदः स्वीकर्तव्यः भवति। किन्तु अत्र जलूकादिवत् सङ्क्रमणमत्र न उपदिष्टमस्ति। किं तर्हि? विज्ञानमात्रं सङ्क्रमणश्रुतेरर्थः। पुनरपि तदेव उच्यते विज्ञानमात्रं तदनुभवमात्रम् अत्र सङ्क्रमणशब्दस्य अर्थत्वेन स्वीक्रियते, न तु वस्तुतः अत्र प्राप्तिः। प्राप्तिश्चेत् अवश्यं भेदः स्वीकर्तव्यः भवति। ननु मुख्यमेव सङ्क्रमणं श्रूयते उपसङ्क्रामति इति चेत् तर्हि उपसङ्क्रामति इति शब्देन मुख्यप्राप्तिरेव खलु उच्यते वाच्यविधया इति चेन्न। अन्नमये अदर्शनात्। अन्नमये नास्ति खलु, अन्नमयम् उपसङ्क्रामति इति नास्ति। न हि अन्नमयम् उपसङ्क्रामतः बाह्यादस्मात् लोकात् जलूकावत् सङ्क्रमणं दृश्यते अन्यथा वा? तत्र अन्नमयम् उपसङ्क्रामतः यः इदानीम् एषः अन्नमयम् उपसङ्क्रामति इति तु नास्ति। अतः तत्र बाह्यादस्मात् लोकात् जलूकावत् नाम अस्मात् लोकात् अन्नमयं प्राप्नोति, जलूकावत् प्राप्नोति इति अन्नमय पर्यायेपि अभविष्यत्। कदा अभविष्यत्? यदि उपसङ्क्रमणशब्दस्य वस्तुतः प्राप्तिः इति यदि अर्थः अभविष्यत् तदानीं बाह्यात् लोकात् अन्नमयम् उपसङ्क्रामति इत्यपि अभविष्यत्। किन्तु अन्नमयपर्याये उपसङ्क्रमणमेव न श्रूयते, न दृश्यते वा। मनोमयस्य बहिर्निर्गतस्य विज्ञानमयस्य वा पुनः प्रत्यावृत्या आत्मसङ्क्रमणम् इति चेत् पुनः प्रश्नः, विज्ञानमयो वा तत्र मनोमयो वा वृत्तिरूपेण बहिर्गच्छति खलु। तर्हि वृत्तिरूपेण बहिर्गच्छति तदेव पुनः यदा आयाति तदानीं स्वात्मानं लभते इत्यस्मिन् अर्थे उपसङ्क्रमणम् इति शब्दस्य अर्थः व्याख्यातव्यः इति पूर्वपक्षिणः आशयः। कः आशयः? मनोमयः वा विज्ञानमयो वा वृत्तिरूपेण बहिः गच्छति यदा पुनः यदा आयाति तदानीं स्वात्मानं प्राप्नोति, तादृशप्राप्तिरेव अत्र उपसङ्क्रमणशब्दस्य अर्थः इति स्वीकर्तव्यम् इति पूर्वपक्षिणः आशयः।
तदपि न सम्भवति इति सिद्धान्तेन निराक्रियते इति चेन्न स्वात्मनि क्रियाविरोधात् अन्यः अन्नमयम् अन्यम् उपसङ्क्रामति इति प्रकृत्य मनोमयः विज्ञानमयो वा स्वात्मानमेव उपसङ्क्रामति इति विरोधः स्यात्। अर्थात् अन्नमय तत्र प्राणमय आनन्दमय पर्यायेषु विज्ञानमय मनोमयादि भिन्नः नाम तद्भिन्नः कश्चन उपसङ्क्रामति इति श्रूयते। इदानीं यदि मनोमय विज्ञानमय पर्याये मनोमयः एव विज्ञानमय एव स्वात्मानं प्राप्नोति इति यदि उच्यते तदानीं स्वात्मनि कर्मकर्तृविरोधः इति तु अस्त्येव। द्वितीयं तावत् मनोमयः वृत्तिरूपेण बहिर्गच्छति न तु मनोमय एव बहिर्गच्छति। मनोमयः न बहिर्गच्छति, मनोमयः अत्र अस्त्येव, किन्तु मनसः वृत्तिः बहिर्गच्छति। अतः तत्र बहिर्गमनमेव मनोमयस्य नास्ति, मनोमयः अन्तःकरणस्थ एव। तथा च मनोमयः आत्मा अत्र स्थित्वैव स्ववृत्तिद्वारा विषयादिकम् आवृणोति। अतः वस्तुतः बहिर्निर्गमनमेव नास्ति चेत् कथं तत् पुनरागमनस्य प्रवेशार्थकत्वं स्वीकृत्य सः अर्थः कथम् उपसङ्क्रामति इति शब्देन साकं सङ्गमयितुं शक्यते? अतः तदपि न सम्भवति। तथा न आनन्दमयस्य आत्मसङ्क्रमणम् उपपद्यते, एवमेव आनन्दमयस्यापि स्वात्मसङ्क्रमणं तु न सम्भवति। इत्येवं रूपेण कस्यापि तत्र कस्मिन्नपि पर्याये सङ्क्रमणं नाम प्राप्तिरिति मुख्यः अर्थः स्वीकर्तुं न शक्यते। अतः किं? तस्मात् न प्राप्तिः, सङ्क्रमणं नाम न प्राप्तिः अत्र विवक्षिता। नापि अन्नमयादीनाम् अन्यतमकर्तृकं नापि अन्नमयादीनाम् अन्यतमकर्तृकम्, अर्थात् अन्नमयादीनाम् अन्यतमकर्तृकं सङ्क्रमणमपि अत्र न। तथा च अत्र प्राप्तिरपि न। कर्ता कः इति चेत् अन्नमयादयः कर्तारः इत्यपि न, इति द्वयमपि निषिद्धम्। पारिशेष्यात्, तर्हि परिशेषेण किं ज्ञायते? पारिशेष्यात् अन्नमयादि आनन्दमयान्त आत्मव्यतिरिक्तकर्तृकं ज्ञानमात्रञ्च सङ्क्रमणम् उपपद्यते। तर्हि सङ्क्रमणशब्दार्थः कः? ज्ञानमात्रं, विज्ञानमात्रं, ब्रह्मात्मैक्यविज्ञानमात्रं सङ्क्रमणशब्दार्थः। तत् किं कर्तृकम् इति चेदुच्यते अन्नमयादि आनन्दमयान्त आत्मव्यतिरिक्तकर्तृकम्। अर्थात् अन्नमयादि आरभ्य तत्र आनन्दमयपर्यन्तं ये वर्तन्ते तान् व्यतिरिच्य अन्यस्य कर्तृकत्वं वक्तव्यं। तदन्यत् किम्? अन्नमयादि आरभ्य तत्र आनन्दमयान्तं यत् श्रूयते तद्भिन्नः कश्चन आत्मा वर्तते, सः कः इति चेत् ब्रह्मैव। अतः ब्रह्मणः एव अत्र आत्मत्वेन रूपेण यद् ज्ञानं वर्तते, यद् ज्ञानं भवति, यद् अनुभवः नाम ब्रह्मात्मनोः अभेद अनुभवः यः वर्तते तदेव अत्र सङ्क्रमणशब्दार्थः। तदेतस्मिन् ततः प्राक् ज्ञानमात्रत्वे च आनन्दमयान्तस्थस्यैव सर्वान्तरस्य आकाशादि अन्नमयान्तं कार्यं सृष्ट्वा अनुप्रविष्टस्य हृदयगुहाभिसम्बन्धात् अन्नमयादिषु अनात्मसु आत्मविभ्रमः सङ्क्रमणेन आत्मविवेकविज्ञानोत्पत्त्या विनश्यति। यदि ज्ञानमात्रत्वमिति स्वीक्रियते सङ्क्रमणशब्दस्य तदानीं किम्? आनन्दमयान्तस्थस्यैव सर्वान्तरस्य आनन्दमयस्य अन्तः विद्यमानस्य पुच्छशब्देन निर्दिष्टस्य ब्रह्मणः सर्वान्तरस्य अत्यन्तम् अन्तः विद्यमानस्य आकाशादि अन्नमयान्तं कार्यं सृष्ट्वा बाह्यजगत् सृष्ट्वा अनुप्रविष्टस्य तत् सृष्ट्वा तदेवानुप्राविशत् इत्युक्तरूपेण बाह्यं जगत् सृष्ट्वा तत्र यः प्रविष्टः तस्य हार्दाकाशे उपलभ्यमानत्वं प्रतिपादितमस्ति। तथा च हृदयगुहाभिसम्बन्धात् अन्नमयादिषु अनात्मसु आत्मविभ्रमः तथा च बाह्यपञ्चकोशेषु आत्मत्वविभ्रमः यः वर्तते स च सङ्क्रमणेन आत्मविवेकेन नाम सङ्क्रमणात्मक आत्मविवेकः इत्युक्ते इदानीं सङ्क्रमणं नाम ज्ञानं, ज्ञानं नाम परमात्मकं ज्ञानम् इदानीम् आत्मनः अनुभवः। तादृश आत्मानुभवेन ब्रह्मात्मानुभवेन अन्नमयादिषु पञ्चसु कोशेषु यः आत्मत्वविभ्रमः स च आत्मत्वविभ्रमः नश्यति इत्यर्थः, विनश्यति। कुतः? इदानीम् आत्माभिन्नतया अनुभवः जातः इत्युक्ते अन्नमयादि आरभ्य आनन्दमयपर्यन्तं ये अनात्मपदार्थाः वर्तन्ते तेषु अनात्मपदार्थेषु तस्य इदानीम् आत्मत्वबुद्धिर्विनष्टा इत्यर्थः। तदेतस्मिन् अविद्याविभ्रमनाशे सङ्क्रमणशब्दः उपचर्यते न हि अन्यथा सर्वगतस्य आत्मनः सङ्क्रमणम् उपपद्यते।
अतः अत्र संक्रमणशब्दस्य अर्थः न मुख्यप्राप्तिः अपितु प्राप्यते इव इत्युक्ते संक्रमणशब्दः तत्र उपचर्यते। उपचर्यते नाम तत्र लक्षणया प्राप्यते नाम तत्र ज्ञायते इत्यर्थः। वस्तुन्तराभावाच्च यदि वस्तुतः प्राप्तिः वक्तव्या तदानीं वस्तुन्तरत्वम् अथवा भेदः वक्तव्यः। यः प्राप्नोति नाम प्रापणक्रियायाः कर्ता यः वर्तते प्राप्ता सः अनन्तरं यत् प्राप्नोति तयोः भेदः वक्तव्यः। तथा च भेदः अत्र निषिध्यते खलु। अतः भेद एव निषिद्धश्चेत् कथं वस्तुतः प्राप्तिः अत्र सम्भवति। अतः संक्रमणशब्दस्य अर्थः मुख्यप्राप्तिर्न न च स्वात्मनः एव संक्रमणम् एवं खलु। आत्मनः संक्रमणम् इति वा अथवा आत्मभिन्नस्य प्राप्तिरिति वा अत्र अर्थः स्वीकर्तुं न शक्यते। कुतः न हि जलूका आत्मानमेव संक्रामति। जलूका स्वमेव संक्रामति स्वमेव प्राप्नोति इति तु न भवति। अभेदस्तु उच्यते। अभेदश्चेत् इदानीं किं जातं संक्रमणकर्ता स्वयमेव। तर्हि स्वस्य स्वेनैव उपसंक्रमणं न सम्भवति। यथा जलूका स्वात्मानमेव प्राप्नोति इति वक्तुं न शक्यते। तस्मात् सत्यं ज्ञानमनन्तं ब्रह्म इति यथोक्तलक्षणात्मप्रतिपत्त्यर्थमेव बहुभवन सर्ग प्रवेश रसलाभ अभय संक्रमणादि परिकल्प्यते ब्रह्मणि सर्वव्यवहार विषये न तु परमार्थतः निर्विकल्पे ब्रह्मणि कश्चिदपि विकल्पः उपपद्यते। तस्मात् सत्यं ज्ञानमनन्तं ब्रह्म इति यदुक्तम् नाम आरम्भे एव एवं सूत्ररूपेण ब्रह्मणः स्वरूपं यदुक्तं सत्यं ज्ञानमनन्तं ब्रह्म इति तत् यथोक्तलक्षण नाम एवं रूपेण उक्तलक्षण आत्मप्रतिपत्त्यर्थमेव तादृशस्य आत्मनः विज्ञानार्थमेव अनुभवार्थमेव बहुभवनमुच्यते। नाम एतत् सर्वमपि एकमेवाद्वितीयं यद्ब्रह्म तस्य ज्ञानार्थमेव तत्र अध्यारोप अपवादन्यायेन जगतः सृष्टिक्रमः अत्र निरूपितः। तस्माद्वा एतस्मादात्मना आकाशः सम्भूतः इत्यारभ्य या सृष्टिप्रक्रिया उक्ता तस्याः सृष्टिप्रक्रियायाः परमतात्पर्यं कुत्र वर्तते। सत्यं ज्ञानमनन्तं ब्रह्म इति सूत्ररूपेण उक्ते वाक्ये नाम तस्मिन् अर्थे एव वर्तते। तादृश एकमेवाद्वितीयब्रह्मणः अभेदज्ञाने एव वर्तते। अतः बहुभवन सर्गप्रवे नाम बहुभवनं नाम सृष्टिः सर्गः बहुभवन नाम इच्छा अनन्तरं सर्गः सृष्टिः अनन्तरं तत्र प्रवेशः अनन्तरं रसलाभः आनन्दलाभः अनन्तरं अभयप्राप्तिः अनन्तरं संक्रमणम् इत्येतत् सर्वमपि एकमेवाद्वितीयस्य आत्म अभिन्नस्य ब्रह्मणः अनुभवार्थमेव कल्प्यते न तु परमार्थतो निर्विकल्पे ब्रह्मणि कश्चिदपि विकल्पः उपपद्यते। नाम एतत् सर्वमपि परमार्थसति परमार्थरूपेण ब्रह्मणि न सम्भवति। सृष्टिः नास्त्येव। तर्हि सृष्टिवाचकश्रुतीनां सृष्टिप्रतिपादकश्रुतीनां कुत्र तात्पर्यमिति चेत् एकमेवाद्वितीयस्य ब्रह्मणः अनुभवे एव तात्पर्यं तेषां। नाम आत्मनः एकत्वप्रतिपादने एव तेषां सृष्टिवाक्यानां तात्पर्यमित्यर्थः। एतावता अष्टमः अनुवाकः समाप्यते। इदानीम् अन्तिमः अनुवाकः आरप्स्यते। नवमः अनुवाकः। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्चनेति एतगं हवावन तपति किमहं साधुना करवं किमहं पापमकरवमिति स य एवं विद्वानेते आत्मानग्स्पृणुते उभेह्येवैष एते आत्मानग्स्पृणुते य एवं वेद इत्युपनिषत्। यतो वाचो निवर्तन्ते यतः यस्मात् निर्विकल्पात् यथोक्तलक्षणात् अद्वयानन्दात् आत्मनः। यतः नाम पूर्वोक्त सर्वलक्षण लक्षितात् ब्रह्मणः वाचः अभिधानानि नाम तत्र अभिधानानि यानि भवन्ति नामानि तर्हि वाचः द्रव्यादि सविकल्प वस्तु विषयाणि अर्थात् यत्किंचित् द्रव्यं वयं यया संज्ञया येन नाम्ना वयं व्यवहरामः ते इत्यर्थः। नाम तादृशवाचः इत्यर्थः। वाचः वस्तुसामान्यात् निर्विकल्पे अद्वयेपि ब्रह्मणि प्रयोक्तृभिः प्रकाशनाय प्रयुज्यमानानि अन्यप्राप्य अप्रकाश्यैव निवर्तन्ते। अर्थात् एतादृशस्य निर्विकल्पस्य ब्रह्मणः बोधनाय ये च शब्दाः प्रयुज्यन्ते तेषामपि शब्दानां तादृश ब्रह्मणः प्रकाशन सामर्थ्यं न वर्तते। अतः तादृश ब्रह्म प्रकाशयितुं प्रवृत्ताः अपि एते शब्दाः
तद् अप्रकाश्यैव निवर्तन्ते तथा च कस्यापि शब्दस्य तादृश ब्रह्मप्रकाशनसामर्थ्यं नास्ति इत्यर्थः। यतः ब्रह्मणः फलव्याप्तिर्नास्ति इत्यर्थः। अथवा तत्र प्रवर्तक शब्दे विषयप्रकाशनसामर्थ्यं यादृशम् अपेक्षितं तन्न पर्याप्तं। तत्र तत्र गुणो वा जातिर्वा विशेषो वा आत्मनि न वर्तते। अत एव तादृशशब्दाः ब्रह्म प्रकाशयितुं प्रवृत्ताः सन्तोपि तदप्रकाश्यैव निवर्तन्ते। तदेव उक्तं यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति। मन इति प्रत्ययो विज्ञानं तच्च यत्र अभिधानं प्रवृत्तम् अतीन्द्रियेऽपि अर्थे तदर्थे च प्रवर्तते प्रकाशनाय। मनः अपि मनः किं भवति कदाचित् तत्र बाह्य इन्द्रियाणि प्रत्यक्षादिविषयेषु प्रवर्तन्ते। मनः तावत् अतीन्द्रियविषयेषु प्रवर्तते। कदाचित् बुद्ध्यादीनां तादृशसामर्थ्यं किञ्चित् वर्तते। तथापि तेषां प्रकाशनाय प्रवर्तते बुद्धिः। यत्र च विज्ञानं तत्र वाचः प्रवृत्तिः। यावत्पर्यन्तं विज्ञानं गच्छति तावत्पर्यन्तं वाचामपि तादृशपदार्थानां प्रकाशकत्वं तेषां वर्तते। नाम बुद्ध्या यद्यद् विषयीक्रियते ते तावत्पर्यन्तं वाचः अपि गच्छन्ति। तस्मात् सहैव वाङ्मनसयोः अभिधानप्रत्ययोः प्रवृत्तिः सर्वत्र। अतः वाक् मनसयोः अर्थात् यावत्पर्यन्तं मनः गच्छति तावत्पर्यन्तं वागपि गच्छति इति कृत्वा नाम विषयीकरोति इत्यर्थः। अत एव वाङ्मनसोः उभयोरपि युगपत् तत्र अभिधानं सर्वत्र भवति। तस्मात् तत्र ब्रह्मप्रकाशनाय सर्वथा प्रयोक्तभिः प्रयुज्यमानाः अपि वाचः यस्माद् अप्रत्ययविषयात् अनभिधेयात् अदृश्यादिविशेषणात् सहैव मनसा विज्ञानेन सर्वप्रकाशनसमर्थेन निवर्तन्ते। तं ब्रह्मणः आनन्दं श्रोत्रियस्य अवृजनस्य अकामहतस्य सर्वैषणाविनिर्मुक्तस्य आत्मभूतं पुण्यपापे स्वेन विशेषरूपेण शून्ये कृत्वा आत्मानं स्पृणुते एव। अर्थात् यतः ब्रह्म ईदृश शब्दादिभिः अथवा तत्र मनोबुद्ध्यादिभिः अविषयीकृतत्वादेव। किमर्थम् अविषयीकृतम् इति वक्तुं विशेषणानि प्रयुक्तानि तत्र किमिति यस्मात् अप्रत्ययविषयात् नाम प्रत्यय अविषयः इत्यर्थः। अप्रत्ययविषयात् अनभिधेयात् अनभिधेयं ब्रह्म अभिधेय अविषयीभूतं ब्रह्म। अनन्तरम् अदृश्यं दृश्य नाम दृश्यत्वं नास्ति अतएव प्रत्यक्षं न अनन्तरम् इत्यादि विशेषणात् सहैव मनसा विज्ञानेन सर्वप्रकाशनसमर्थेन। अर्थात् यद्यपि मनः विज्ञानं च सर्वप्रकाशनसमर्थं तथापि ते बुद्धिमनसि अपि निवर्तेते। तं ब्रह्मणः आनन्दं तादृशस्य ब्रह्मणः आनन्दं ब्रह्मरूपम् आनन्दं श्रोत्रियस्य अवृजनस्य अकामहतस्य इत्यादि यानि विशेषणानि पूर्वम् उक्तानि तादृशस्य सर्वैषणाविनिर्मुक्तस्य पुत्रैषणा वित्तैषणा लोकैषणा इति एषणात्रयं वर्तते। एतादृश एषणात्रयविनिर्मुक्तस्य आत्मभूतम् अर्थात् स्वात्मनः तत्र अनतिरिक्ततया अभेदेन सः पश्यति। अतः पुण्यपापे तादृशस्य पुरुषस्य ज्ञानिनः पुण्यपापे स्वेन विशेषरूपेण शून्ये कृत्वा अर्थात् धर्माधर्मयोः नाशः भवति। कुतः यदा ज्ञानोदयः तदानीं कर्मणां नाशः। तथा च तत्कृत्वा आत्मानं स्पृणुते एव आत्मानं प्राप्नोत्येव। कः य एवं वेद नाम अस्यां ब्रह्मानन्दवल्याम् एतावत्पर्यन्तं यथा ब्रह्मणस्वरूपमुक्तं तादृशस्य ब्रह्मणः स्वरूपं यथोक्तं वेद जानाति। अद्वैतम् आनन्दं ब्रह्म वेद। एतादृशम् अद्वैतं नाम यो वेदनिहितं गुहायाम् इत्यादिना तत्र हृदयगुहायां विद्यमानत्वेन यद्ब्रह्म निर्दिष्टं तस्मात् ब्रह्मणः अभिन्नतया यः वेद यः जानाति तस्य आत्मभावेन दृष्टे पुण्यपापे निवीर्ये अतापके जन्मान्तरारम्भके न भवतः। यः एवं जानाति आत्मानं ब्रह्म अभिन्नतया जानाति सः पुनः संसारं न प्राप्नोति। कुतः तस्य संसारकारणीभूत निमित्तभूत धर्माधर्मादीनां निषेधः जातः। एवमेव तत्र जन्मान्तरारम्भकं किमपि न अवशिष्टमिदानीं। तत्र संस्कारोऽपि नष्टः अविद्या सम्पूर्णतया नष्टा मूलाविद्या एव नष्टा इति कृत्वा तत्र मूलाविद्यायाः एव अभावे पुनः संसारस्य प्राप्तिः न भवति इति इयम् एवं यथोक्ता अस्यां वल्यां ब्रह्मविद्योपनिषत्
सर्वाभ्यः विद्याभ्यः परमरहस्यं दर्शितम् इत्यर्थः। एवं रूपेण अस्याम् उपनिषदि तत्र परमरहस्यं तत्र उद्घाटितमस्ति। एवं रीत्या आत्मविज्ञानसाधनीभूतं यद् ब्रह्मविज्ञानमत्र प्रतिपादितमस्ति, यदत्यन्तं परमरहस्यं वर्तते। परं श्रेयः अस्यां निषण्णामिति। तर्हि एतादृशज्ञानेन परम श्रेयः प्राप्यते। यथा तत्र सूत्रभूतवाक्ये ब्रह्मविदाप्नोति परम् इत्यत्र उक्तं, तादृश परं प्राप्यते, परप्राप्तिः अत्र सिद्ध्यति इत्युक्त्वा तत्र नवमः अनुवाकः समाप्तः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। यस्माज्जातं जगत्सर्वं यस्मिन्नेव प्रलीयते येनेदं धार्यते चैव तस्मै ज्ञानात्मने नमः। ओम शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं व्रतमवादिशं सत्यमवादिशं तन्मामावीत तद्वक्तारमावीत आवीन् माम् आवीत् वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। एतावता तत्र तैत्तरीयोपनिषदः ब्रह्मानन्दवल्याः व्याख्यानमाला अत्रैव समाप्यते। ये श्रोतारः तेभ्यः अपि धन्यवादाः। विशेषतः तत्र विवेकानन्द विश्वविद्यालयस्य सर्वेभ्यः अहं विशेषतः तत्र जपरसिद्धानन्द स्वामिपादाः वर्तन्ते, तेषां तत्र आज्ञया मया एताः कक्षाः स्वीकृताः सन्ति। अतः अत्र ये प्रतिभागिरूपेण समागताः तेभ्यः सर्वेभ्योऽपि अहं विशेषेण धन्यवादं समर्पयामि। यतः भवताम् अत्र उपस्थित्या एव अहम् आन्तम् इदं पाठयितुं समर्थः अभवम्। अतः विशेषेण ये अत्र इदानीम् उपस्थिताः तेभ्यः सर्वेभ्योऽपि एवमेव तत्र ये तावत् कक्षायाः नियतरूपेण चालयितुं तत्र सञ्चालकाः प्रतिदिनम् आगताः तेभ्योऽपि सर्वेभ्योऽपि प्रतिभागिभ्यः अपि विवेकानन्द विश्वविद्यालयस्य सर्वेभ्योऽपि अहं विशेषेण पक्षतः किमपि वक्तव्यमस्ति चेत् वक्तुं शक्नुवन्ति। अस्तु तर्हि नमो नमः महोदय। वक्तव्यमस्ति वा? न, धन्यवादः। संस्कृतेन सर्वम् अभवत्, अतः बहु सन्तुष्टः अस्मि। धन्यवादः महोदय, वयं भाग्यवन्तः। तत्र क्लेशः अनुभूतो वा भवद्भिः? क्लेशः अनुभूतो वा भवद्भिः? न न न महोदय, कुत्रचित्? न न। धन्यवादः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।